ಮುಖ್ಯ ಇವರಿಗೆ ಮುಖ್ಯ ದೇವ್ರ ಮುಂದೆನೆ ಹಾಂ ಹಾಂ ನರಸಿಂಹ ಜಯಂತಿ ಆಯ್ತಲ್ಲ ಹಾಂ ಹಾಂ ಗುಡ್ 2 ಗಂಟೆ ದರ್ಶನ ಆಗಲಿಲ್ಲ ಅಲ್ಲ ಅದೇ ಹೇಳ್ತಾ ಇದ್ದೆ ಅವರಿಗೆ ನಮ್ಮ ಗಣಪಾಟಿಗಳಂತ ಪ್ರೀಸೊಬ್ಬರು ಮುಂಚೆ ಇದ್ದರು ಅವ್ರ ಗಣಪತಿ ಇಲ್ಲೇ ಮಾಡ್ತಾರೆ ಯಾಕಂದರೆ ದೇವರೇ ಇಲ್ಲಿ ಇರಬೇಕಾದ್ರೆ ಇದು ಬರ್ತಾ ಹೋಗ್ಬಿಟ್ಟು ಎಲ್ಲ ಹಾಕೊಂಡ್ಬೇಕಾದ್ರೆ ಗುರು ಬ್ರಹ್ಮ ಗುರು ವಿಷ್ಣು ಗುರು ದೇವೋ ಮಹೇಶ್ವರ ಗುರು ಸಾಕ್ಷಾತ್ ಪರಂ ಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ ಗುರವೇ ಸರ್ವಲೋಕಾನಾಂ ವಿಶದೇ ಭವರೋಗಿಣಾಂ ನಿಧಯೇ ಸರ್ವವಿದ್ಯಾನಾಂ ಶ್ರೀ ದಕ್ಷಿಣಾಮೂರ್ತಯೇ ನಮಃ ವಾಗರ್ಥಾವಿವ ಸಂಪೃಕ್ತೋ ವಾಗರ್ಥಃ ಪ್ರತಿಪತ್ತಯೇ ಜಗತಃ ಪಿತರೋ ವಂದೇ ಪಾರ್ವತಿ ಪರಮೇಶ್ವರೋ ಕಲ್ಯಾಣಾದ್ಭುತಗಾತ್ರಾಯ ಕಾಮಿತಾರ್ಥಫಲದಾಯಿನಿ ಶ್ರೀಮದ್ವೆಂಕಟನಾಥಾಯ ಶ್ರೀನಿವಾಸಾಯ ಮಂಗಳಂ ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ ಲೋಕಾಭಿರಾಮಂ ಶ್ರೀರಾಮಂ ಭೂಯೋ ಭೂಯೋ ನಮಾಮ್ಯಹಂ ಆಗಮಾರ್ಥಂ ದೇವಾನಾಂ ಗಮನಾರ್ಥಂ ರಕ್ಷತಾಂ ಕುರುವೇ ಗಂಧಾರಂ ತತ್ರ ದೇವತಾಹ್ವಾನದಾಂಜಲಂ अपसर्पन्तु ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारः तेन शन्ति शिवाग्नया अपक्रामद भूताद्याः सर्वे ते भूमिभारकाः सर्वेषां विरोधेन पूजा कर्म समारभेत पृथ्वी त्वया शिवालोका देवी त्वं विष्णुना कृता पञ्चधारय मां देवी पवित्रं कुरुशासनं प्रणमस्यातुर्भरं ऋषिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ओम आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्सुवरों शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे क्रौञ्चद्वीपे रमणकवर्षे ऐन्द्रकखण्डे अमेरिकादेशे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि 6 संवत्सराणां मध्ये श्रीमतो मंगलकर श्री शार्वरी नाम संवत्सरे उत्तरायणे वसंत ऋतो वैशाख मासे शुक्लपक्षे पौर्णम्यां शुभतिथौ वासरः सौम्यवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषेण विशिष्टायामस्यां शुभतिथौ ममोपात्त समस्त दुर्दक्षेद्वार श्री परमेश्वर प्रीत्यर्थम् अस्य देवदेवोत्तमस्य देवता सार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्डादिनायकस्य सपरिवार समेत श्री सत्यनारायण स्वामी देवता प्रीत्यर्थम् मासे मासे कर्तव्या एतन्मास प्रयुक्त श्री महागणपति पूजा आदित्यादि नवग्रह पूजा पूर्वक श्री सत्यनारायण व्रत पूजा किं कर्म करिष्यमाणः सर्वेषां भक्त महाजनानां जातकरीत्या समस्त ग्रहदोष पीडा परिहारार्थं देशे स्थितां समस्त व्याधि निवारण द्वारा क्षिप्रमेव आरोग्य भाग्यता सिद्ध्यर्थं लोक समस्त सन्मंगलावाप्त्यर्थं श्री सत्यनारायण संपूर्णानुग्रह सिद्ध्यर्थं पौर्णिमांग महागणपति पूजा नवग्रहाराधना पूर्वक सत्यनारायण व्रतं कर्म करिष्ये सत्यमया प्रवेचरताय गुणविशेषतर विशिष्टायां अस्यां शोभातिथौं अस्यमानस्या गोत्रोद्भवस्यां गोत्रोद्भवस्यां भानक्षत्रिमराशोजास्यां केशवोपाभूषणः नक्षत्रमकराशोजातायाः वाणिश्रीनाम्यः आसीनमानस्यां स्वाति नक्षत्रराशोजातस्यां ईशानाम्यः उत्तरानक्षत्रकन्याराशोजातायाः नीलश्यामशमनः उपानक्षत्रिमराशोजातः सीतालक्ष्मणाम्यः आसीनमानक्षत्रम्बालक्ष्मसेर्याधीर्याधीर्यं विद्याविजायनाम्यः धर्मात् चतुर्वेदात् फलप्रदाचितिर्विशेषेण तन्मूलावाक्यं महालक्ष्मी समेत सत्यनारायण कृपाकटाक्षरङ्गफलसिद्ध्यर्थं सायङ्कालाङ्ग आचरिताङ्ग रथपूजाराधनाख्यम् आचार्यमुखेन कारयिष्ये गोत्रोद्भवस्य शिवगोत्रोद्भवस्य रोहिणी नक्षत्रपुरुषराशोजास्यां राजेश्रीनाम्यः पूर्वाषाढनक्षत्रोजास्यां श्रीकान्तनाम
नैत्रपकाशवसगोत्रोद्भवस्यां श्रवणनक्षत्रमकरराशोजातस्यां श्रीरामशरमणः श्रीवत्सगोत्रोद्भवस्यां उत्तरानक्षत्रे उत्तरानक्षत्रोजातायाः मरगतं नाम्यः श्रीवत्सगोत्रोद्भवस्यां ज्येष्ठानक्षत्रवृश्चिकराशोजातस्य वैद्यनाथशर्मणः रोहिणीनक्षत्रयुवराशोजातायाः जयन्ती नाम्यः चित्तानक्षत्रकन्याराशोजातस्य राधाकृष्णशर्मणः विशाखनक्षत्रतुलाराशोजातायाः स्वर्णाम्भानाम्यः अस्य गोत्रोद्भवस्यां साकलगोत्रोद्भवस्या चित्तानक्षत्रे तुलाराशोजातस्य रामपानामदेस्यां धर्मकान्तायाः मृगशिरानक्षत्रे वितराशोजातायाः रेणुकम्बनाम्यः यजमानस्य कुमारस्य मृगशिरानक्षत्रमतराशोजातस्य अरुण्णामधेयस्य तस्य धर्मकान्तायाः श्रीनक्षत्रमेषराशो जातायाः खेलेनाम्यः यजमानस्य पौत्रिकायाः उत्तराभाद्रानक्षत्रमेषराशो जातायाः देवी नाम्यः द्वितीय पौत्रिकायाः उत्तराभाद्रानक्षत्रमेषराशो जातायाः जयानाम्यः कुमार्याः अश्विनीनक्षत्रमेषराशो जातायाः आरती नाम्यः अस्य यजमानस्य सहकुटुम्बवर्गाणां गोत्रोद्भवस्यां कश्यपगोत्रोद्भवस्य ऋतुप्रोड्नामधेयस्यां चेगलगोत्रोद्भवस्यां सौजन्यानाम्यः वल्लेट्लगोत्रोद्भवस्यां स्वातिनक्षत्रराशोजात्यां उमामहेश्वरी नाम्यः श्रीनन्दनानामधेयस्य ज्येष्ठानक्षत्रस्य सुप्रजानाम्यः पुनर्वसो नक्षत्रराशो जातायाः अस्य यजमानस्य गोत्रोद्भवस्य लक्ष्मीकान्तनामधेय सुचित्रानाम्यः गौतमसगोत्रोद्भवस्यां पुष्यवेनक्षत्रकर्काटकराशोज्यं वेङ्कटरमणमूर्तिनामधेयस्य धर्मकान्तायाः सुन्दरे सुब्रह्मण्यामधेयस्य मनोजनामधेयस्य भानुरेखानाम्यः वेङ्कटदायनासमर्थनामधेयस्य वेङ्कटदाये शिशिरिष्णामधेयस्य वसिष्ठगोत्रोद्भवस्य धनिष्ठानक्षत्रं मकरराशो जातायाः जयरामखण्डामकरराशोस्य उत्तराषाढनक्षत्रञ्जनानाम्यः मूलानक्षत्रराशो शङ्करनामधेयस्य मौद्गल्यस्य गोत्रोद्भवस्य दीपक्नामधेयस्य अरुन्धतीनाम्यः ऋतोनामधेयस्य जयसिकानाम्यः अकुलनाम सहकुटुम्बानां गिरीशगोत्रोद्भवस्य रेवती नक्षत्रे मीनराशो जातस्य रामचन्द्रशर्मणः मृगशिरानक्षत्रराशो जातायाः उषानाम्यः मृगशिरानक्षत्र वृषभराशो जातायाः उषानाम्यः धनिष्ठानक्षत्रकुम्भराशोऽस्य विकासनामधेयस्य पुष्यवेनक्षत्रकर्काटकराशोऽस्य विलासशर्मणः उत्तरानक्षत्रराशो जातायाः वृषानाम्यः अस्य यजमानस्य सहकुटुम्बानां काश्यपस्य गोत्रोद्भवस्य नैनन्देशायनामधेयस्य तस्य धर्मकान्तायाः नाम्यः भाद्रानक्षत्रमीनाशो जातायाः देवयानी नाम्यः अस्य यजमानस्य सहकुटुम्बवर्गाणां गोत्रोद्भवस्य भारद्वाजसगोत्रोद्भवस्य रामानुजं शर्मणः धर्मकान्तायाः वीरक्षत्रराशोजातनाम्यः सह कुटुम्बवर्गाणां गोत्रोद्भवस्य मधुसगोत्रोद्भवस्य गोत्रोद्भवस्य कृतिकानक्षत्रराशोकान्तायाः शत्रुकुम्भराशो जातायाः नम्बराम्यः सह कुटुम्बवर्गाणां यदो नक्षत्रजातायशो जातस्य गोत्रोद्भवस्य गोत्रोद्भवस्य स्वातिनक्षत्रे स्वातिनक्षत्र तुलाराशो जातस्य श्रीनिवासशर्मणः तस्य धर्मकान्तायाः मूलानक्षत्रे धनराशो जातायाः जानकी नाम्यः यजमानस्य कुमारस्य अश्विनीनक्षत्रमेषराशो जातस्य चैतन्यगणेशनामध्या कुमार्याः अश्विनीनक्षत्रमेषराशो जाता लक्ष्मी श्रीविद्यानाम्यः सह कुटुम्बवर्गाणां श्रीमानस्य गोत्रोद्भवस्य मार्कण्डेयगोत्रोद्भवस्य चित्तानक्षत्रकन्याराशो जातस्य रविनामधेयस्य धर्मकान्तायाः धनिष्ठानक्षत्रे मकरराशो जातायाः गायत्री नाम्यः पूर्वाषाढनक्षत्रो जातायाः पूजा नाम्यः सह कुटुम्बवर्गाणां सर्वेषां भक्तमहाजनानां क्षेमस्थैर्य धैर्य वीर्य विजय अभयाैरारोग्यैश्वर्याभिवृद्ध्यं धर्मात् चतुर्विधाः फलप्रदासिद्ध्यर्थं विशेषेण समस्तसङ्गलाभाप्त्यर्थं महालक्ष्मी समेता श्री सत्यनारायणस्वामिनः कृपाकटाक्षरङ्गबलसिद्ध्यर्थं चिन्तितमनोरथाङ्गबलसिद्ध्यर्थं देशे स्थितानां समस्तविधादिव्याधिरुजनादिरोगनिवृत्तिद्वाराङ्ग समस्तसङ्गलाभाप्तिद्वाराङ्ग सत्यनारायणप्रीत्यर्थं पूजाख्यं कर्म करिष्ये कारयिष्ये सहस्राक्षरा परमेव्यो चंद्रग्रहं श्वेतवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य आग्नेय दिग्भागे समचतुरस्राकारं दले अस्मिन् बिम्बे भगवन्तं भोर्भवत्सवः चंद्रग्रहं ध्यायामि स्थापयामि पूजयामि ओम अग्निर्मोधादेव प्रकृतिं अपाकुप्रेताकुं सजन्मदे
शोनामृतविभवान्द्रक्षरानवेशनि यच्छानशर्मसप्रथाः क्षेत्रस्य वदनावेगमिदेने भजगामसि गामश्वं भूषयित्वासुरां प्रणाधीतृषेः अंगारकं रक्तवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य दक्षिणदिग्भागे त्रिकोणाकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः अंगारकं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम उद्भूत्य स्वाग्ने प्रजनार्घ्ये विष्टापूर्ते सकं कृते चामयं च पुनकरणभाग्यस्वागतं युवात्मन्वादागं चैतन्यवेदम् इदं विष्णुचक्रमे त्रेधानिदेवदं समूढस्वागं सुरे विष्णोर्नाटमविष्णोः कृष्णवशिष्णोस्त्रये स्वविष्णोस्योरसेनोः ध्रुवमसविष्णवविष्णवे त्वा प्रियङ्गकुलिकाश्यामं रूपेण रथमं बुधं सौम्यं सौम्यगुणमेश्वरमुदुधनुमाम्यहं बुधग्रहं पीतवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य ईशानदिग्भागे बाणाकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः भगवन्तं बुधग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम बृहस्पते जुमद्युपाकितवञ्चनेषु यद्दीदयच्छवदरत प्रजातरस्मादस्त्रवणं देहेषु चित्रम् इन्द्रमरुत्वयवायुषो मयाचार्याते विवस्वरस्य तव प्रणीते तव चोरचन्दुमाविवासन्तकवैस्य विग्रहाः ब्रह्मजज्ञानं प्रथमवरस्ताचरेमरुत्सुजो वेनावः सबोध्या उपवासविष्टा सतस्थयो निमतनस्य विवाहः बृहस्पतिग्रहं कनकवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य उत्तरदिग्भागे दीर्घचतुस्राकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः बृहस्पतिं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम शुक्रं दे अन्यच्च धरं दे अन्यच्चोपे हनियोरिवासि विश्वाहिमाया वसुसरावो भद्रादे भूषमिहरादरस्तो इंद्राणि वासुनानि सुबन्धे महावश्रवन् नश्यस्यावरन्दिरदसामरदेवैः इंद्रं भोषुरत्सुरहिवामहे जनेभ्यः अस्माकमस्तु केवलः शुक्रग्रहं श्वेतवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य प्राग्दिग्भागे पंचकोणाकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः शुक्रग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम शमग्रग्रस्य छन्नस्तवसूर्यः शम्वातो वात्परवावसृतः प्रजापतेन त्वनेतानि न्यो विश्वा जातानि वदिता बभूव यत्कामस्तेजोमस्तन्नोऽस्तवयज्ञस्यामुपदयोरयेण इमं यमप्रस्थानमासीनाङ्गिरोभिपितृभिः संविधानः आत्मा मन्त्राः कविशस्ताभन् पेनाराजकविचामानयस्व शनैश्चरग्रहं नीलवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य पश्चिमदिग्भागे नीलधनुराकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः भगवन्तं शनैश्चरं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम कयानश्चित्रः भूतोते सदा वृतसकाः कयाचनिष्ठया वृता आयुगो पृष्ठरक्रमेकसुन्दरमातरमुनः पितरं च प्रयन् स्वाहा यत्ते देवी निरद्राभूतनामदेवासविचर्यम् इदं ते यद्दिश्याम्यायुषो नर्मध्यात्तता जीवपितुमध्ये प्रवक्तः राहुग्रहं धूम्रवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य नैऋत्यदिग्भागे शूर्पाकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः राहुग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम केतुं गण्मन्नकेतुरेषो मर्यापेशेः सबधद्भिरजायताः ब्रह्मादेवानाः पदिवेकवीनामृतभ्यानामहेशोमगाणाः शेनामृद्राणागस्वतुर्वनानाकुसोमपवित्रमत्तेभ्यर्वन्ने सचित्रचित्रं चित्रगन्धवर्षे चित्रः च सचित्रद्रुम्बयोधां चन्द्रं रिम्रवीरं ग्रहन्तं चन्द्रचन्द्रावरग्रहदेवस्व केतुग्रहं चित्रवर्णम् अधिदेवता प्रत्यदेवता सहितं सूर्यग्रहस्य वायुव्यदिग्भागे ध्वजाकारमण्डले अस्मिन् बिम्बे ओं भूर्भुवत्सवः केतुग्रहं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम ब्रह्मदेवी सरस्वती वाजे विरवाजिनीवती धीनाममित्रियवत् ब्रह्मजज्ञानपदमनस्तादुषीमतसुरजो वेनावः सबोध्यापुवासविष्टा सतत्रयो निमसरस्तिवः सत्त्वमिवोदितवनापनन्तो यत्र धीरामनसावाचमक्रदा अत्रासकाः यस्य ज्ञानदानेवधरेशाः लक्ष्मीनिघ्नादिवाचि इदं विष्णुर्विचक्रमे त्रेधानितिरेवतुलं समूढवश्चसागं सुरे गौरीविमागसलिलानि चक्षत्येकपदेतिपदी साचक्षते अष्टापदी नवपदी बभूषि सहस्राः अक्षरपरमेव्योमन्न कद्रुद्राय प्रचेतसे मे दुष्टमाय द्रव्यसे ओचेम छन्दमगं हृदे अस्मिन् बिम्बे ओं भूर्भुवत्सवः पत्नी समेत ब्रह्मा विष्णुमहेश्वरं ध्यायामि आवाहयामि स्थापयामि पूजयामि ओम इंद्रं वो विश्वरस्परवामहे जनेभ्यः अस्माकमस्तु केवलः तमीशानं जगतस्तस्यशस्पतिं जीवं जन्मभोजे भूमहे वयं
पूषाणो यथा वेदसामसत्कृते रक्षितामार्दब्धस्वस्तये जातवेदसे सुनवाम सोममनामे यतो निदः दिवेदः सनः परिषदति दुर्गान् विश्वानामेव सिन्धं दुरितातिग्निः गणानान्वा गणपतिमुपवामहे कविं कवीनामं श्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणं स्वतः निःशृण्वन्नोतिभिः सीदसादनम् क्षेत्रस्य पतिना वेगं विधेनेव जयामसि गामश्वं पोषयित्वा सनो प्रदातीदृशे यत यन्द्रभयामहे ततो नो भयं कृधि मखपञ्चकृतपदन्नभूतये विदुषो विदोदेहि वास्तोऽस्मरेकृतहरियस्त्वान् स्वामेशो न विवो भवानः यत्त्वेमहे प्रतिपन्नो न दर्शसने नित्यपदेशिष्टदुःखपदे त्र्यम्बकं यजामहे सुगन्धिर्मुष्टिवर्धनम् पूर्वार्कमिव वन्दनां मृत्यो मुक्षीरामृताः ईश्वरैकं सर्वभूतानां तामिहोपक्वये श्रियौ अस्मिन् धान्ये इन्द्राद्यष्टदिक्पालक दुर्गादि सात्पुण्यदेवतां आवाहयामि स्थापयामि पूजयामि आवाहित सपरिवार समेत आदित्यादि नवग्रहादिभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पादं समर्पयामि हस्तयोः अर्घ्यवर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि ओं भूर्भुवत्सुवः स्नानं समर्पयामि स्नानानन्तरम् आचमनं समर्पयामि वस्त्रोपवीताभरणार्थे अक्षतां समर्पयामि दिव्यपरिमलगन्धान् धारयामि गन्धस्योपरि अलङ्करणार्थे अक्षतां समर्पयामि हरिद्राकुङ्कुमसिन्दूरादि मन्त्रद्रव्याणि समर्पयामि ओं सूर्याय नमः ओं चन्द्राय नमः ओं अंगारकाय नमः ओं बुधाय नमः ओं बृहस्पतये नमः ओं शुक्राय नमः ओं शनेश्वराय नमः ओं राहवे नमः ओं केतवे नमः ओं इंद्रादि अष्टदिक्पालकेभ्यो नमः ओं दुर्गादि सात्पुण्यदेवताभ्यो नमः पत्नी समेत ब्रह्मा विष्णु महेश्वराभ्यां नमः सपरिवार समेत आदित्यादि नवग्रहाय नमः नानाविध परिमलपत्र पुष्पाणि समर्पयामि अत धूपः ओं दूरसि दूरदूरतन्दोरतयोः अस्मान् दूरसितन्दोर्वयं वयं दूरास्त्वं देवानामधि आवाहित आदित्यादि नवग्रहाय नमः धूपमाग्रापयामि स्थापिता दीपं दर्शयामि धूपदीपानन्तरमाचमनं समर्पयामि परिमलपत्रपुष्पाणि समर्पयामि नैवेद्यम् ओं भूर्भुवत्सवः ऋतन्त्वा सत्येन परिज्ञामि अमृतमक्षोमृतोपत्रणमते स्वाहा ओं प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणि महात्मानभत्वाय आवाहितादित्यादि नवग्रहादिभ्यो नमः पुरतस्थिता साक्षाफलं नैवेद्यं निवेदयामि भोजनमध्येवानिं समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि फलदासनं समर्पयामि पूगीफलताम्बूलं समर्पयामि हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणां समर्पयामि समस्तोपचारपूजां समर्पयामि ॐ भास्कराय विद्महे महादिव्याय धीमहि तन्नो आदित्यः प्रचोदयात् आदित्यादि नवग्रहादिभ्यो नमः नीराजनं दर्शयामि आचमनं समर्पयामि परिमलपत्र पुष्पाणि समर्पयामि रक्षां धारयेत् जय बोलो श्री सत्यनारायण भगवान की जय यो वेदादो स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेण स्वयं परस्य महेश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष ग्रहाधिप नमः सूर्याय चन्द्राय मंगलाय बुधाय च शुक्रशनिभ्यश्च राहवे केतवे नमः मृत्युंजयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः आवाहितादित्यादि नवग्रहादिभ्यो नमः मृत्युंजयाय नमः प्रार्थनं समर्पयामि अनया पूजया सपरिवार समेत आदित्यादि नवग्रहाः सुप्रीता सुप्रसन्ना वरदा भवन्तु सर्वेषां भक्तमहाजनानां जातकरीत्या नवग्रहदोष पीडा परिहारोस्तु देशे नवग्रह अनुकूलता सिद्धिरस्तु पूर्व संकल्पित प्रकारेण श्री लक्ष्मी समेत सत्यनारायण पूजां करिष्ये अत ध्यानं ध्यायेत् सत्यं गुणातीतं गुणत्रय समन्वितं लोकनाथं त्रिलोकेशं कौस्तुभाभरणं नृसिंहं नीलवर्णं वेदवासं श्रीवत्सपदपूजितं गोविन्दं गोकुलानन्दं ब्रह्मादेरविभूषितं नमस्ते शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुद्ध्या
गगनानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नमस्तेऽस्तु महामाये श्रीपीठे सुरबोधिरे शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कलशे अस्मिन् बिम्बे च लक्ष्मी समेता श्री सत्यनारायणं ध्यायामि आवाहयामि स्थापयामि पूजयामि अथ द्वारपालक पूजां करिष्ये पूर्वद्वारे द्वादशे महाविजयाय नमः विजयाय नमः दक्षिणद्वारे द्वादशे महाराय नमः सुरंगाय नमः पश्चिमद्वारे द्वादशे महाराय नमः कमलाक्षाय नमः उत्तरद्वारे द्वादशे शंकरदेव नमः पद्मन्ये नमः मध्ये श्री लक्ष्मी समेत सत्यनारायण स्वामिने नमः द्वारपालक पूजां समर्पयामि पीठ पूजां करिष्ये पीठस्य अधोभागे अथाशक्त्याय नमः सिंहासनस्य आग्नेय कोणे कूर्माय नमः नैऋत्य कोणे ज्ञानाय नमः वायु कोणे वैराग्याय नमः ईशान्य कोणे ऐश्वर्याय नमः पूर्व दिशि धर्माय नमः दक्षिण दिशि ज्ञानाय नमः पश्चिम दिशि वैराग्याय नमः उत्तर दिशि ऐश्वर्याय नमः पीठ मध्ये मूलाय नमः नाराय नमः पत्रे नमः कर्णिकाय नमः कर्णिका मध्ये संसत्वाय नमः तमसे नमः तमसे नमः सूर्यमंडलाय नमः सोममंडलाय नमः वह्निमंडलाय नमः मध्ये श्री सत्यनारायणाय नमः पीठ पूजां समर्पयामि इंद्राय नमः अग्नये नमः यमाय नमः निदेय नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः मध्ये श्री सत्यनारायण स्वामिने नमः दिक्पालक पूजां समर्पयामि ओम नानारत्नसमायुक्तं स्वर्णपीठं विराजितम् आसनं देवदेवेश प्रीत्यर्थं प्रतिगृह्यता लक्ष्मी समेत श्री सत्यनारायणाय नमः आवाहयामि आसनं समर्पयामि नारायण नमस्ते स्तोत्रगानमदारक गृहानुपाद्यं देवेशां सौख्यवर्धने लक्ष्मी समेत श्री सत्यनारायणाय नमः पादयोः पाद्यं समर्पयामि व्यक्ताव्यक्तस्वरूपाय ऋषिकवरये नमः मया निवेदितो भक्त्या अर्घ्योऽयं प्रतिगृह्यता श्री सत्यनारायण स्वामिने नमः हस्तयोः अर्घ्यं समर्पयामि मन्दाकिनस्तु यद्वारे सर्वपापहरं शुभं तदजङ्कल्पितं देवा सम्यक् आचम्यता त्वया मुखे आचमनम् आचमनीयं समर्पयामि अत स्नानम् आपोगिष्ठामयो भुवस्तानपूर्जे दधातः महेरणाय चक्षसे यो शिवतमूलसस्तस्य पाजयनः कुशलेव मातरः तस्मारङ्गमामो यस्य क्षयाय निन्वथ आपो जनवेदाचनः शुद्धोदकस्नानं समर्पयामि ॐ आप्यायस्व समेतुने विश्वतः सोमवृष्टियोन् भवावाचस्य सङ्गते क्षीरेण स्नपयामि अग्निवीण पुरोहितं यज्ञस्य देवभृत्विजम् होमकामं रत्नधातवम् श्री लक्ष्मी समेत सत्यनारायण स्वामिने नमः क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि दधिस्नानाभिषेके विनियोगः ॐ दधिग्रावण्णो अकारिषं शिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरन् तृण आयोगं शितारिषत् दधिना स्थापयामि ईशत्वोर्जे वायवस्तदेवो वस्तविता प्राप्रयत श्रेष्ठतमाय कर्मणः श्रीदधिस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ॐ स्वादः पवस्व दिव्याय जन्मने स्वादुरिन्द्रासि ज्योतिरसि तेजोसि देवो वस्सवितो पुनः त्वच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येन स्तपयामि अग्नाय वीतये गणानो हव्यदातये निहोतारसि बर्हिषे मधुमातारुतायते मधुक्षरन्ति सिन्धवः मार्वेण सन्तोषधेः मधुनक्तमुतोषसि मधुमः पार्थिवगं व्रजः मधुब्जोरस्त्वनः पिता मधुमान्नो वनस्पतिर्मधुभागं नस्तु सूर्यः मा दीर्घावो भवन्तु नः मधुना स्तवयामि शन्नो देवीरविष्टयः वो भवन्तु पीतये शय्यो रविश्रवन्तु नः ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय
स्वगंहसः फलैः समयामि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। लक्ष्मी समेत सत्यनारायणाय नमः। पंचामृत स्नानानन्तरं नीराजनं दर्शयामि। जय बोलो श्री सत्यनारायण भगवान की जय। आभोगिष्ठामयो भुवस्नानपोषे दधातन महेरणाय चक्षसे यो शिवतमोरसस्तस्य भाजयते ननः उशतेरिव मातरः तस्मात् अरङ्गमामभूयस्य क्षयाय निर्वध आपो जनयत जनः शुद्धोदकस्नानं समर्पयामि। ॐ वेदसूक्तसमायुक्ते यज्ञसावसमन्विते सर्ववर्णप्रदे देवावासदे प्रतिगृह्यतात्। श्रीलक्ष्मी समेत सत्यनारायणाय नमः। वस्त्रार्थम् अक्षतां समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विदेहमग्रश्रेष्ठं प्रीत्यर्थं प्रतिगृह्यतात्। दिव्यपरिमलगन्धान् धारयामि। ब्रह्म विष्णु महेशेन निर्मितं ब्रह्मसूत्रकं यज्ञोपवीतनामेन प्रियतां गणापतिः उपवेतार्थम् अक्षतान् समर्पयामि। शालेयान् अक्षतान् श्वेताः चन्द्राभान् विमलाशताः गृहाण सत्यदेवेशः पुराणपुरुषोत्तम अलङ्करणार्थे अक्षतान् समर्पयामि। चित्रचित्रचितयन्तमस्मे चित्राक्षरचित्रनं वयोधान् चन्द्रं रवीरं गृहन्तं चन्द्रचन्द्राभिर्गृह्णते युवस्वा। लक्ष्मी समेत सत्यनारायणाय नमः। हरिद्राचूर्णं समर्पयामि। मंगलद्रव्याणि समर्पयामि। मल्लिकार्जुनदेवारित्येवमय प्रभो मया वृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतात्। पुष्पमालिकां समर्पयामि। पुष्पैः पूजयामि। ॐ केशवाय नमः। पादौ पूजयामि। नारायणाय नमः। बुद्धौ पूजयामि। माधवाय नमः। जङ्घे पूजयामि। आकुवाहनाय नमः। ऊरु पूजयामि। विष्टरश्रवसे नमः। कटिं पूजयामि। कुक्षिस्ताङ्गिलभुवनाय नमः। उदरं पूजयामि। शङ्खचक्रगदाशारङ्गपाणये नमः। बाहुं पूजयामि। कम्बुकण्ठाय नमः। कण्ठं पूजयामि। पूर्णेन्दुनिभवक्त्राय नमः। वक्त्रं पूजयामि। कुन्दकुण्डमलदन्ताय नमः। दन्तान् पूजयामि। नासाग्रमौक्तिकाय नमः। नासिकं पूजयामि। सूर्यचन्द्राग्निधारिणे नमः। नेत्रे पूजयामि। सहस्रशिरसे नमः। शिरः पूजयामि। श्रीलक्ष्मी समेत सत्यनारायणाय नमः। सर्वाङ्गानि पूजयामि। अथ नाम पूजां करिष्ये। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ संकर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अलोचनाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। श्री सत्यनारायण स्वामिने नमः। नाम पूजां समर्पयामि। महालक्ष्मी नमः। पद्मासनाय नमः। हरिहरप्रियाय नमः। इंदिराय नमः। लोकमात्रे नमः। दैत्यदर्पापहारिण्ये नमः। सुरासुरपूजिताय नमः। श्री महालक्ष्मी नमः। लक्ष्मी पूजां समर्पयामि। अथ अष्टोत्तर पूजां च करिष्ये। ओम श्री सत्यदेवाय नमः। ओम सत्यात्मने नमः। ओम सत्यभूताय नमः। ओम सत्यपुरुषाय नमः। ओम सत्यनाथाय नमः। ओम सत्यसाक्षिणे नमः। ओम सत्ययोगाय नमः। ओम सत्यज्ञानाय नमः। ओम सत्यज्ञानप्रियाय नमः। ओम सत्यनिधये नमः। ओम सत्यसंभवाय नमः। ओम सत्यप्रभुवे नमः। ओम सत्येश्वराय नमः। ओम सत्यकर्मणे नमः। ओम सत्यपवित्राय नमः। ओम सत्यमंगलाय नमः। ओम सत्यगर्भाय नमः। ओम सत्यप्रजापतये नमः। ओम सत्यविक्रमाय नमः। ओम सत्यसिद्धिदाय नमः। ओम सत्याच्युताय नमः। ओम सत्यवीराय नमः। ओम सत्यबोधाय नमः। ओम सत्यधर्माय नमः। ओम सत्याग्रजाय नमः। ओम सत्यसंतुष्टाय नमः। ओम सत्यवराहाय नमः। ओम सत्यपरायणाय नमः। ओम सत्यपूर्णाय नमः। ओम सत्योषधाय नमः। ओम सत्यशाश्वताय नमः।
ओम सत्य प्रवर्धनाय नमः ओम सत्य विभवे नमः ओम सत्य ज्येष्ठाय नमः ओम सत्य श्रेष्ठाय नमः ओम सत्य विक्रमणे नमः ओम सत्य धन्विने नमः ओम सत्य वेदाय नमः ओम सत्य वेद्याय नमः ओम सत्य पीयूषाय नमः ओम सत्य वायाय नमः ओम सत्य मोहाय नमः ओम सत्य स्वानंदाय नमः ओम सत्य सागराय नमः ओम सत्य तमसे नमः ओम सत्य सिंहाय नमः ओम सत्य मृगाय नमः ओम सत्य लोकपालकाय नमः ओम सत्य स्थिताय नमः ओम सत्योषधाय नमः ओम सत्य दिक्पालकाय नमः ओम सत्य धनुर्धराय नमः ओम सत्याम्बुजाय नमः ओम सत्यवाक्याय नमः ओम सत्य गुरवे नमः ओम सत्य न्यायाय नमः ओम सत्य साक्षिणे नमः ओम सत्य समृद्धाय नमः ओम सत्य समृद्धाय नमः ओम सत्य बन्धये नमः ओम सत्य वायवे नमः ओम सत्य शिशुराय नमः ओम सत्यानंदाय नमः ओम सत्यानंदाय नमः ओम सत्य श्रीवादाय नमः ओम सत्य विजयाय नमः ओम सत्योदराय नमः ओम सत्य हृदयाय नमः ओम सत्य कमलाय नमः ओम सत्य नाराय नमः ओम सत्य हसाय नमः ओम सत्य बाहवे नमः ओम सत्य मुखाय नमः ओम सत्य दंष्ट्राय नमः ओम सत्य नासाय नमः ओम सत्य श्रोत्राय नमः ओम सत्य चक्षुषे नमः ओम सत्य शिरसे नमः ओम सत्य मुकुटाय नमः ओम सत्याभरणाय नमः ओम सत्यायुधाय नमः ओम सत्य श्री वल्लभाय नमः ओम सत्य गुप्ताय नमः ओम सत्य पुष्कराय नमः ओम सत्य गुणाय नमः ओम सत्य भामावताय नमः ओम सत्य ग्रहरोगिणे नमः श्री समेत सत्यनारायण स्वामिने नमः अष्टोत्तर पूजां समर्पयामि सर्वेषां भक्तमहाजनानां सकल इष्टकाम्यार्थसिद्धिरस्तु श्री लक्ष्मी समेत सत्यनारायण स्वामी संपूर्णानुग्रह सिद्धिरस्तु। परिमलपत्रपुष्पाणि समर्पयामि नैवेद्यं विश्वामित्र ऋषिः सविता देवता गायत्री छन्दः ऋतन्त्वा सत्येन परिषिञ्चयामि अमृतमस्तु अमृतोपस्तरणमसि स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणि महात्मा अमृतत्वाय सपरिवार समेता श्री सत्यनारायणाय नमः पुरतस्थिता गोधूम सपादभक्षं नैवेद्यं निवेदयामि भोजनमध्ये पानीं समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि पुरराचमनं समर्पयामि पूगीफल ताम्बूलं समर्पयामि हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणां समर्पयामि समस्तोपचार पूजां समर्पयामि अथ नीराजनम् ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ओम इदं विष्णुर्विचक्रमे प्रेदानि पदे पदं नमो नमस्य भागं सुरे। सपरिवार समेत श्री सत्यनारायणाय नमः मंगलतीराजनं दर्शयामि आचमनं समर्पयामि परिमलपत्र पुष्पाणि समर्पयामि रक्षां धारयेत्। जय बोलो श्री सत्यनारायण भगवान की जय। जो वेदालो स्वर प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रभृतेन स यः परमहेश्वरः। मंत्रपुष्पं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणं पदे पदे पापोऽहमागमारमापापापापसुममान् त्राहि मां करुणादेव शरणागतवत्स अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नमस्कारान् समर्पयामि सत्यनारायणं देवं वन्दे कामदं प्रभो लीलया विततं विश्वं येन तस्मै नमो नमः। क्षतमृत्यवः भयशोकमनस्तापाः नश्यन्तु भवसर्वदा मनसाभीष्ट प्रार्थनां समर्पयामि। अनगा पूजया सपरिवार समेत श्री सत्यनारायणाय नमः सुप्रीता सुप्रसन्ना वरदा भवन्तु। व्यासं वसिष्ठनत्तारं शक्रे पौत्रमकल्मषं
पराशरात्मकं वन्दे शकटादं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। श्री सत्यनारायण व्रत संपूर्ण फल सिद्ध्यर्थे कथा श्रवणं करिष्ये। प्रथमोऽध्यायः। ಹಂಗೆ ಇರಲಿ ದೇವ್ರನ್ನ ನೋಡಿಲ್ಲ. Shaunaka and 88,000 other rishis assembled in the forest of Naimisharanya and asked Maharshi Suta, the narrator of the Purana, O Maharshi, please tell us how mankind can attain salvation. Maharshi Suta answered, even Narada Muni had asked Lord Vishnu, the consort of Lakshmi, the same question. Let me repeat what Lord Vishnu told Narada. Please listen carefully. Narada, during one of his regular journeys to various worlds, came to the earth. There he saw people suffering as a result of their past deeds. To remove their sufferings and offer salvation, Narada travelled to Vishnuloka and found Lord Vishnu adorned with conch, chakra, gada and lotus in his 4 hands, and a garland around his neck. Narada spoke humbly, O Supreme Lord, the Saviour of the destitute and the troubled, I surrender at thy feet. Lord Vishnu greeted him and asked, tell me what you want, and I will fulfill your wishes. Narada replied, O Bhagavan, people on earth are suffering in many ways as a result of their past sinful deeds. Please bestow thy grace and reveal to me as to how they can be helped. Lord Vishnu replied, mankind can rid itself of all its sorrows by performing a puja called Satyanarayana Puja. This puja, when performed according to the religious rites, will bring happiness, peace of mind and wealth in this lifetime and salvation beyond. On hearing this, Narada was filled with joy and addressed Lord Vishnu, O Lord, in your infinite grace, please tell me the details of the puja that you just mentioned, how and when to perform it, and who has performed it before. Lord Vishnu answered, this puja can be performed on a full moon day. One must invite his friends and relatives and perform the puja with devotion, offering fruits, ghee, milk, curd, butter, wheat flour, sugar and honey to God. After the puja is completed, he must read the story of Lord Satyanarayana and then distribute prasadam to everyone. The puja thus performed will bring fulfillment of one's wishes, particularly in Kali Yuga. This puja can bring contentment. Chapter 2. Maharshi Suta continued, addressing the assembled rishis. O rishis, I will now tell you who have all observed the Satyanarayana Vrata in the past. Once there lived a poor Brahmin in the beautiful city of Kashi. Plagued by the acute hunger, he used to wander about in search of Lord. Lord Vishnu took the form of an old man, appeared before the poor Brahmin and asked, friend, why are you wandering aimlessly? The Brahmin replied, sir, I am a very poor man. Unable to bear the pangs of hunger, I beg for alms. Sir, if you know a way out of this misery, please tell me. Lord Vishnu, who was in the guise of an old man, replied, O Brahmin, Lord Satyanarayana grants the wishes of all his devotees and removes their sorrows. So you should perform his puja and reap its benefits. Lord Vishnu then explained the details of Satyanarayana Vrata to the Brahmin and disappeared. The poor Brahmin resolved to perform the puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind fixed on only one thing, namely the puja. That day he got a lot of money, with which he bought fruits and milk, curd and honey, and performed the puja with his friends and relatives. With Satyanarayana Swami's grace, he shed his poverty and lived contented life. Every month on the full moon day, he performed the puja and finally attained moksha. Maharshi Suta continued, one day, when this Brahmin from Kashi was observing Satyanarayana Vrata, a woodcutter entered his house and asked for water. Seeing the Brahmin perform the puja, the woodcutter inquired about the puja. The Brahmin, who had been bestowed with Lord Vishnu's grace, spoke, this is called Satyanarayana Vrata. One who observes the Vrata will be blessed by the Lord. To hear this, he learned the proper way to perform the puja, ate the prasad that was offered and went his way.
With Lord Satyanarayana in his mind, the woodcutter resolved that he would observe the Vrata with whatever he was going to earn by selling firewood that day. He went to that part of the city where rich people lived, sold the firewood, and made twice the normal profit. Pleased with his luck, the woodcutter brought bananas, sugar, ghee, milk, curd, honey, and wheat flour, and performed the Satyanarayana Puja with his friends and relatives. By Lord Satyanarayana's grace, he too acquired enough wealth, lived comfortably, and finally attained moksha. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। जय बोलो श्री सत्यनारायण भगवान की जय। Chapter 3 Maharshi Sutta continued, O basic of ascetics, I will not tell you the story further. In the olden days, there lived a wise king by the name Ulkamukha. He had mastered all his senses and always spoke the truth. He used to go to the temple every day and offer gifts to the Brahmins. His lotus-faced wife was a pure and pious woman. One day, the royal couple was performing the Satyanarayana Puja at the banks of the river Bhadrashila. At that time, a merchant called Sadhu sailed by. Seeing the king perform some puja, Sadhu stopped his boat, got out, and addressed the king humbly. O king, would you kindly tell me what you are doing with such devotion and concentration? The king replied, O Sadhu, I have no children. In order that I may be blessed with children, I am worshipping Lord Almighty Satyanarayana. On hearing this, Sadhu spoke humbly. O king, please tell me how to perform this puja. I would like to observe the vrata as I too have no children. The king told him all the details. Sadhu returned home and with great joy told his wife what they should perform Satyanarayana Puja, which will fulfill their desire to have children. He then resolved to perform the puja after the child was born. By the divine grace, Sadhu's wife Leelavati soon conceived, and in due courses gave birth to the beautiful girl who was named Kalavati. One day, Leelavati reminded her husband of his promise to perform Satyanarayana Puja. Sadhu told his wife that he would do the puja at the time of his daughter's wedding and got too busy with his work. In the meantime, Kalavati grew up and blossomed into a lovely girl. Sadhu sent out messengers to find out suitable bridegroom for his daughter. One of his messengers found a good-natured and handsome boy in Vaishya family from Kanchinagar. Sadhu found the boy to be suitable match for his daughter and celebrated her marriage with great pomp and show. But Sadhu completely forgot about the Satyanarayana Puja, and the Lord placed a curse on Sadhu. Then one day, Sadhu went on a business trip with his son-in-law. He stopped to trade at Ratanpur, which was ruled by King Chandraketu. During the time he was in Ratanpur, some thieves robbed the king's treasury and were running away. The king's soldiers followed them in hot pursuit. The frightened thieves threw all the things they had robbed near Sadhu and his son-in-law and escaped. Finding the king's treasure near Sadhu and his son-in-law, the king's soldiers thought that they were the thieves, arrested them, and brought them before the king. The king asked them to be chained and thrown into prison. Because of Lord's Maya, nobody even listened to what Sadhu had to say in his defense. King Chandraketu also confiscated all the merchandise. Lord Satyanarayana's spirits did not spare even Sadhu's wife. Some robbers broke into her house and Leelavati lost everything. One day, Kalavati was very hungry and went out to the house. She wandered here and there and stopped at the house where Satyanarayana Puja was being performed. She stayed at that place until the puja was finished and ate the prasad that was offered. When she reached home, it was very late in the night. Leelavati asked her where she had been. Leelavati told her mother that she was listening to Satyanarayana Puja in somebody's house. Leelavati at once remembered her husband's promise to perform the puja and resolved to observe the Satyanarayana Vrata herself. She collected all her relatives and friends, prayed to Lord Satyanarayana to forgive their sins.
Lord Satyanarayana was pleased with Leelavati's fears. He appeared before the king Chandraketu in his dreams and told him to release the two merchants from prison as they were not the real thieves. If the king failed to do so, Lord Satyanarayana warned the kingdom, wealth and the children would all disappear. Next morning, the king told his counselors about the dream and ordered Sadhu and his son-in-law to be released and brought before him. The latter were frightened and stood before the king with bowed heads. The king talked to them gently and said, "You two have suffered greatly because of your fate, but now there is nothing to fear." The king returned the merchandise, gave them new clothes and gifts, and bade them goodbye. जय बोलो श्री सत्यनारायण भगवान की Jai. चतुर्थोध्याय Chapter 4. Sadhu and his son-in-law loaded their boat with the riches given to them by the king and sailed homewards. Lord Satyanarayana wanted to test Sadhu further. He took the form of ascetic with the trembler, appeared before Sadhu and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana in disguise, Sadhu laughed mockingly and said, "You Brahmin, were you thinking of stealing my things? We do not have any valuable in the boat except leaves and creeper plants." Whereupon Lord Satyanarayana replied, "O Sadhu, so be it." The god then disappeared in great haste and stood by the seashore. When Sadhu went into his boat and discovered to his horror that his boat was filled with leaves and green plants, just as he falsely told the ascetic. Sadhu saw at the sight, but he was revived by his son-in-law who spoke, "This might be the curse of ascetic. He must be mischief. Let us go to him and ask for his forgiveness." The two merchants went into the seashore where the ascetic was meditating. They fell at his feet and rapidly begged for his forgiveness. Pleased by Sadhu's devotion, the Lord said, "Sadhu, do not weep. You suffer because you have broken your promise time and again." Oh, hearing this, Sadhu prayed to God, "O Lord, even Brahma and other devas grown in your Maya cannot come. I pray according to my limited knowledge. Please show me true form and blessing." Upon hearing this, God was pleased and granted their wishes, restoring his merchandise in the boat and disappearing. The two merchants then joyfully sailed homewards. On reaching their hometown, they sent a messenger to the lords to inform them their safe arrival. At the time, Leelavati and Kalavati were performing Satyanarayana Puja. Leelavati quickly finished the puja and asked his daughter to do so. She then hurried to the seashore to meet her husband Kalavati. In the eagerness to meet her husband, forgot to eat the prasad and rushed to the seashore. The actions of her eager Lord Satyanarayana, he caused the boat and her husband to drown in the sea. Not finding her husband, Kalavati started weeping. All their wanderers struck and fighting. Sadhu was not lost to know what to do. Thinking it was Lord Satyanarayana's Maya, he announced to everybody he would perform Satyanarayana Puja and pray to Lord Satyanarayana again and again. "O Sadhu, your daughter did not eat the prasad in her haste to see her husband, and so I made him the boat disappear. Let her go home and take the prasad and return." On hearing this, Kalavati rushed home and ate the prasad. When she returned to the seashore, she found to her joy her husband on the boat. Then Sadhu returned home happily with his relatives, performed Satyanarayana Puja on every full moon day. With God's grace, he enjoyed all the comforts in the world and finally attained salvation.
Jai. Chapter 5. Maharshi Sutta continued. Once there was a king lived in Tungadvaja who underwent a lot of misery because he refused Satyanarayana Prasada. One day after hunting, he was resting under a tree. Cowherds were happily performing Satyanarayana Puja nearby. The king invariably refused the prasad they offered. When he reached his place, he found that his kingdom, all his sons, his wealth, and everything had disappeared. Then it occurred to him that Lord Satyanarayana was probably angry with him. He went back to the cowherds, protested himself before Lord Satyanarayana, and performed the puja with great devotion. The Lord showered with blessings, and the king regained everything he had lost earlier. He lived happily and reached Vaikuntha after his death. Maharshi Sutta said, O holy man, I have narrated to you the Satyanarayana Katha, which was originally told by Lord Vishnu to Narada Muni. By observing this vrata, mankind can attain salvation. In his Kali Yuga, observance of vrata can lead to gratification of one's wishes. Thus ended the narration of Maharshi Sutta, after which Sharuka and other rishis returned to their respective places. जय बोलो श्री सत्यनारायण भगवान की जय। ओम ततो देवावन्तनो गतो विष्णुर्विदक्रमे पृथिव्या सप्ततामभिः इदं विष्णुर्विदक्रमे त्रेधानि ददे पदम् तस्य वागुंसुरे त्रीणि पदानि जग्र विष्णुर्गोपादान्यः ततो धर्माणि धारयन् विष्णु कर्माणि पश्यत गतौ व्रतानि पश्पशे इन्द्रस्य गज्जस्सकाः तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः यदेव दक्षुरादधम् तद्विप्रासोदिमन्यवो जाग्रवागं तस्य विन्धते विष्णोर्यः परमं पदम् राजाधिराजाय प्रसज्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यो वेदादो स्वरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रवर्तनीयस्य यः परश्वमहेश्वरः सांगाय सायुधाय सर्वालंकार भूषिताय श्री सत्यनारायण स्वामिने नमः। वेदोक्त मंत्र पुष्पं समर्पयामि छत्रं समर्पयामि चामरे बीजगामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकं समर्पयामि अश्वारोहण गजारोहण रथारोहण समस्त राजोपचार शक्योपचार भक्त्योपचार षोडशोपचार पूजां समर्पयामि। स्वामिनः स्वस्ति मंत्रार्थाः सत्याः वराः स्वस्ते महान्त प्रार्थयन्तु तथास्तु। देवदेवोत्तमस्य देवताः सार्वभौमस्य अखिलाण्डकोटि ब्रह्माण्डादिनायकस्य अकार उकार मकार ओंकार प्रणव स्वरूपस्य सकल सच्चिदानंद विग्रहस्य सपरिवार समेत श्री सत्यनारायण स्वामिने नमः। अस्मिन् देवालये नित्योत्सव पक्षोत्सव मासोत्सव अयनोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्धि प्रदो भूयास्तामिति महान्त प्रार्थयन्तु तथास्तु। दिनाचरित पौर्णिमांग श्री सत्यनारायण व्रत पूजा विधानेन श्री सत्यनारायणः सुप्रीत सुप्रसन्नो वरदो भूत्वा सर्वेषां भक्त महाजनानां निरोगाः निरुपद्रवाः नित्य संतोषयुक्ताः परिपूर्ण आयुरारोग्य ऐश्वर्यादीनां उत्तरोत्तराभिवृद्धि प्रदो भूयास्तामिति महान्त प्रार्थयन्तु तथास्तु। देशे स्थिता समस्त व्याधि निवारण द्वारा क्षिप्रमेव आरोग्य भाग्यता सिद्धि द्वारा श्री सत्यनारायण संपूर्ण अनुग्रह सिद्धिरस्तुति महान्त प्रार्थयन्तु तथास्तु। सर्वे जनाः सुखिनो भवन्तु तथास्तु। सन्मङ्गलानि भवन्तु तथास्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं मनीषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। ॐ जय
लक्ष्मी रमण स्वामी जय लक्ष्मी रमण